मुनित्रय प्रार्थना येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्या संप्रदाय प्रवर्तकेभ्यो मुनिभ्यो महद्भ्यो गुरुभ्यः। अस्यां कक्षायां जस्त्व प्रकरणम् अनुवर्तयिष्यामः। We were dealing with 8454 sutram in the last class. कश्चन शेषभागः वर्तते तस्य तत् शेषभागम् अनुसृत्य वदामः। अत्र 8453 सूत्रे शेषभागः झसीति किम् इति प्रत्युदाहरणम्। जलां जस् झसि इत्युक्तम्। झसि परे जला जस्त्वं भवति इति। यदि परे झस् न भवति अत्र जस्त्वं न भवति इति उदाहरणीयं भवति। उदाहरणम् एतद् उच्यते। दद दाने इति धातुः ददते इति रूपम्। तस्मात् दद् तस्मात् तप्रत्ययः निष्ठा तप्रत्ययः। अत्र ता इति झस् नास्ति, तद् खर्मध्ये वर्तते। So here दद् प्लस् ता इति स्थिते दकारः झल् एव, किन्तु तकारः झस् नास्ति। तेन जलस्थाने झस् न भवति। पुनः खरिच इति वक्ष्यमाणसूत्रेण द्वितीय दकारस्य तकारादेशो भवति। दत्त प्लस् ता दत्तः गिवेन् इत्यर्थः। Another example, दा इति दुदाञ् दाने जुहोत्यादिगणः। ददाति इति लट् रूपम्। तस्मात् लटि मध्यमपुरुषद्विवचनं। मध्यमपुरुषद्विवचनं थस्। सो दा प्लस् थस् इति स्थिते अत्र जुहोत्यादिगणत्वात् द्वित्वं दा दा थस् इति। अत्र थस् इति अस्य निद्वत् भावः। सार्वधातुकम् अपित् निद्वत् इति 1 to 4 सूत्रेण तस्य निद्वत् भावः। तेन स्नाभ्यस्तयोरातः लोपः इति नीति परे लोपः इति 6412 सूत्रेण दा इत्यस्मिन् ह्रस्वत्वं भवति, नाम आकारस्य लोपं भवति। So it becomes दद् न तु ह्रस्वत्वम् आकारस्य लोपः। दद् प्लस् थस् इति भवति। अत्र दद् इति दकारः झल् एव, किन्तु तत् परे थकारः खर् भवति, न तु जस्। अतः हरिच इति सूत्रेण दकारस्य तकारो भवति, दत्तः इति रूपं भवति। Another example of the same dhatu, उत्तम पुरुष बहुवचनम्। उत्तम पुरुष बहुवचनं मस् इति लटिलकारे। सो दा प्लस् मस् इति स्थिते द्वित्वं दा दा मत्स् मस्। अभ्यासस्य ह्रस्वत्वं दा
दा मस् इति स्थिते मस्सपि ङिति इति कृत्वा नाभ्यस्तयोरातः इति आकारस्य लोपः धातौ सो दद् प्लस मस् इति भवति अत्र दद् इति द्वितीय दकारः झल्लेव किन्तु मस् इति मा अत्र एतद् जस् न भवति इति कृत्वा दद्मः इति रूपं भवति दद्मः मीन्स we are giving एवमेव दुधाय धारण पोषणयोः इति धातो लट्लकारे उत्तम पुरुष बहुवचनम् धा प्लस मस् अत्र जुहोत्यादि गणस्थः धा द्वित्वं भवति धा धा मस् इति भवति अभ्यासस्य ह्रस्वत्वम् and then जस्त्वं च धा प्लस मस् इति स्थिते अत्र नाभ्यस्तयोरातः इति आकारस्य लोपः दद् प्लस मस् इति भवति अत्र दकारः झल्लेव किन्तु मकारः यस् नास्ति इति कृत्वा अत्र दकारस्य जस्त्वं न भवति तेन दद्धुमः इति रूपं भवति then we will go to the next sutram 8454 अभ्यासे चर्च जलां जस्सिति अनुवर्तते अभ्यास विषयकः आदेशः चर्च चर्रपि भवति इति that means we have taken jalam jas jalam abhyase jalam char bhavati jascha bhavati iti अर्थः स्वीकरणीयः अभ्यासे वर्तमानानां जलां चरादेशो भवति चकारात् जश्च भवति इति अत्र कश्चन सन्देहः भवति सहजत्वेन किमिति अभ्यासे जलः वर्तन्ते जश्चु भवति चर् भवति इति उक्तत्वात् झल् मध्ये चतुर्विंशति अक्षराणि सन्ति कस्य अक्षरस्य जस्त्वं भवति कस्य अक्षरस्य चर्त्वं भवति इति सन्देहः भवति तदर्थम् एवं तस्य स्पष्टीकरणम् उच्यते अत्र झल् मध्ये चतुर्विंशति अक्षराणि भवन्ति तद् विधा विभज्य स्वीकृतं चेत् अत्र झसः जस् जलः जस् इति 10 अक्षराणि भवन्ति खल् इति 14 अक्षराणि भवन्ति तेषां संयोगः एव झल् इति प्रत्याहारः तस्य प्रत्याहारद्वयेन तस्य विभाजनं कुर्मः जस् इति 10 अक्षराणि खल् इति 14 अक्षराणि तो एवं अत्र स्पष्टीकरणं भवति जस् इत्यस्य जस्सु भवति खल् इत्यस्य चर् भवति एवमेव रीत्या उदाहरणानि अपि स्वीकुर्मः नौ उदाहरणं प्रथमम् अभ्यासस्य खः चर्त्वादेशस्य उदाहरणं वदामः खन् विदारणे खन् इति खकारः खकारः खल् मध्ये वर्तते खन् विदारणे तस्मात् सन् प्रत्ययः इच्छार्थे सन् प्रत्ययः तो तस्य इडागमो भवति द्वित्वं भवति खन् खन् प्लस् इस् इति अभ्यासस्य कार्याणि फलादिशेषः ख कुहो स्युः इति खकारस्य छकारः तस्य इत्त्वमपि भवति तनि अतः इति सूत्रेण तनि अभ्यासे अकारस्य इकारो भवति so that becomes a chi and then चकारस्य चकारो भवति चर्त्वेन so इत्वेन चर्त्वेन that becomes cha becomes chi
So abhyasa is converted to chi. Kan plus isu plus shappu plus ti. Kanishati iti rupam bhavati. Chikhanishati iti rupam bhavati. Kanitu michyati ityartha. Another example, chida dvaidhikarane, cutting into two pieces. Tasmat san prachayah. Atra vitvam chid chid plus s अभ्यासस्य हलादि शेषत्वं छी इति चर्त्वं च प्रकृत सूत्रेण इत्वं च सनि अतः अकारस्य इत्वं इति अभ्यासस्य so it becomes ची ची छिद् स अत्र कश्चन विशेषः वर्तते छे अत्र ची इति अस्मात् ची इति ह्रस्व छिद् इति अत्र छकारः वर्तते छेच इति 6171 सूत्रेण उगागमो भवति so it becomes चित् plus छिद् so उगागमस्य चुत्वेन चित् इति तकारः तकारात् परे चकारः वर्तते तवर्ग चवर्गयोः संयोगः वर्तते अत्र तकारस्य चवर्गे कृते that becomes चिच् चिच् plus छिद् plus again छिद् plus स अत्र दकारः दकारात् परः सकारः खरिच इति सूत्रेण दकारस्य चर्त्वं भवति चिच्छित् स तस्मात् शप् प्लस् तिप् चिच्छित्स्यति चिच्छित्सति इति रूपं भवति छेत्तुमिच्छति इत्यर्थे. Another example, we are starting the dhatu for the sake of sun with the takara. Takaram achaste ityarthe tatkaroti tadachaste iti vartikena 3126 सूत्रे वार्तिकेन निचि प्रत्ययो भवति. निचि निचः इष्टवत् भावो भवति तेन टेर् लोपः. सो ठकारी इति स्थिते ठकार प्लस ई इति स्थिते टेर् लोपे ठकार प्लस ई सो ठकारी इति संप्रत्ययात् संप्रत्ययस्य अंगम. सो ठकारी प्लस सन् क्रीडागम सहित सन् ठकारी प्लस इस् सो द्वित्वं ठ ठकारी ठकारी अभ्यासस्य हलादिशेषः ठ सो ठ ठकार ईशति इति रूपम् अभ्यासस्य चर्त्वं प्रकृतसूत्रेण टकारः सनि अतः इति इकारः ति तिठकारी तिठकार ईशति इति रूपं भवति. And then another धातु स्था धातुः तस्मात् सन् स्था गति निवृत्तौ अतः द्वित्वं स्था स्था सन्. अत्र स्था इति शर्पूर्वः खय वर्तते. अत्र तकारः शर्मध्ये भवति थकारः कैबञ्चे भवति. अभ्यासस्य शर्पूर्वः खयः इति 7461 सूत्रेण स्था इत्यस्य अभ्यासस्य थकारः शिष्यते सकारः लुप्यते तेन था इति भवति अभ्यासः. अत्र ह्रस्वत्वं था इति अत्र प्रकृतसूत्रेण थकारस्य चर्त्वं तकारः. सो दिस् बिकम्स with itvam that becomes ti plus sthasati sta plus s plus shap plus ti tisthasati. अत्र आदेश प्रत्यययोः इति अत्र स्था इत्यस्य स्था गति निवृत्तौ इत्यस्य सकारस्य आदेशः धात्वादेः सः सः इति सूत्रेण. सो आदेश प्रत्यययोः इति सूत्रेण तकारस्य षत्वं भवति तेन पुनः तकारे कृते अत्र तुत्वं भवति.
तिष्ठासति इति रूपं भवति। तिष्ठासति इत्युक्ते स्थातुमिच्छति इत्यर्थः। Another example, तत्करोति तदा च स्टे इति 3126 सूत्रेण वार्तिकेन निच् प्रत्ययः फकारम् आचष्टे इत्यर्थे निच् प्रत्ययः। यथा पूर्वं इष्टवत् भावः इकारस्य लोपो भवति, फकारी इति नियन्तरूपं भवति, तस्मात् सन् इडागम सहित सन्। तो फकारी फकारी इस् इति भवति। अत्र अभ्यासः फकारी हलादिशेषः हा इत्वं सनि अतः इति इत्वं फि फकारस्य चर्त्वं प्रकृतसूत्रेण फकारः। So it becomes the abhyasa becomes pi fakara isati iti rupam bhavati. Then we will go to the examples on abhyasasya yashah jastva adesha. Udaharanani uchyante bhu plus san bhu saptayamiti dhatu vadiganastah तस्मात् सन् प्रत्ययः इत्वं भू भू स शप् प्लस् टिप् भू भू सति अभ्यासस्य ह्रस्वादेशः भू तस्य जस्त्वं प्रकृतसूत्रेण। So that becomes भू becomes अत्र भकारः becomes बकारः। So भू अभ्यासः भू भवति, बुभूषति। अत्र बुभू प्लस सति इति स्थिते आदेश प्रत्यययोः इति सकारः प्रत्ययः इति कृत्वा अस्य सत्वं भवति, बुभूषति इति रूपं भवति, भवितुमिच्छति इत्यर्थः। Another example of अभ्यासस्य जस्त्वस्य जस्त्वादेशः। अद भक्षणे इति धातुः तस्मात् सन् लुङ् सनोः घसुलु इति 247 सूत्रेण धातोः अद धातोः घस् आदेशो भवति। So instead of ad, we have to use ghas as the dhatu. So ghas plus san iti sthite ghas ityasya dvitvam ghas plus s shap tip. So abhyasah ghas tasya haladi sesatvam itvam atra kuhostyuhu कुहोस्युः इति घकारस्य कुत्वं भवति। तो झकारः भवति, घकारस्य झकारः। तो तस्य जस्त्वं भवति, झकारस्य जस्त्वं जकारः। तो इडागम इत सहित जकार। So it becomes G. The abhyasa ghas will become G. So G plus ghas plus s plus sa ti. Atra saha si ardhadhatuke iti 7449 sutrena atra ghas iti prathama sakarasya sakaro bhavati. So jighatsati iti rupam bhavati. Jighatsati means Attumichati ityartha, khaditumichati ityartha. Another example, dhaukru gatau iti dhatuhu tasmat san pratyayah. So dhauk iti dhatuhu, dhauk idagama sahita sakarah chap tip abhyasah dhauk iti haladi sesatvam. So dhau iti शिष्यते। अत्र ह्रस्वत्वम् औकारस्य ह्रस्वः एच इग् ह्रस्वादेशे इति
147 सूत्रेण अत्र औकारस्य उकारो भवति. So it becomes डू डू ढौ डूढौ की सति डूढौ की सते आत्मनेपदम्. अत्र जस्त्वं डू इत्यस्य जस्त्वेन डू भवति. डूढौ की सते गन्तुम् इच्छति इत्यर्थः. अत्र सप्लिमेंट इति रीत्या विषयद्वयं भवति. अत्र यस्त्वे चर्त्वे च करणीये प्रकृतिचरां प्रकृतिचरो भवन्ति इति वाक्यं. तस्य भावः प्रकृतौ आदेशपूर्वं स्थानिवत्वं चरां भवति चेत् आदेशः अपि चर्यैव भवति. तस्य उदाहरणं स्वीकुर्मः. चि इति चयने इति धातुः. अत्र धातौ चि इति चकारो भवति. तो प्रकृतिचरः सः. तस्य इडागमसहित सन् द्वित्वं चि चि इषति. अत्र चि इति अभ्यासः. तत् चर्. तो आदेशोऽपि चर् एव भवति. तो चकारः एव भवति. तो already इत्वम् is there. So चिचीषति इति रूपं भवति. चिचीषति means चयनं कर्तुम् इच्छति इत्यर्थः. Another example, ठीकृ गतौ अथवा ठीकृ व्याख्याने इति धातोः इडागमसहित सन्. एतद् आत्मनेपदी धातुः पूर्ववत्सनः इति आत्मनेपदं भवति. सम्प्रत्ययस्य अपि ठीक ठीक प्लस इषते इति रूपं भवति. अत्र अभ्यासः टी त टीक टीक इषते. तकारस्य तकारः चर् एव. तस्य प्रकृतिचरः आदेशोऽपि चर् एव भवति. तकारः एव भवति. तो फलादिशेषत्वं ह्रस्वत्वं क्रियते. टिटि टिटि किसते इति रूपं भवति. टिटि किसते धातौ इडागमसहित इस् प्लस टी टी किसते इति भवति. टिटि किसते इति रूपं भवति. Another example of अभ्यासस्य चर्त्वस्य तन विस्तारे इति धातुः. तन् प्लस इस् इडागमसहित सकारः. तन् एतद् आत्मनेपदं परस्मैपदं स्वीकुर्मः. तन् तन् प्लस इषति. अभ्यासः तन्. फलादिशेषत्वं त. एतद् चर् एव. तो चरः चर् एव भवति. त. तो तत्र इत्वं सनि अतः इत्वं तितनिषति इति रूपं भवति. Then the second vakyam is प्रकृतिजशां प्रकृतिजशः भवन्ति. अत्र धातुः जकारेण यदि आरभ्यते तद् प्रकृति जस् भवति. तो तस्य आदेशोऽपि जस् एव भवति. उदाहरणत्वं जन जनने इति जुहोत्यादिगणः जजन्ति इति रूपम्. अथवा we can take जनि प्रादुर्भावे जायते इति रूपम्. You can take either of the dhatus. So जन् प्लस इस् इति स्थिते जन् इत्यस्य अभ्यासः. जन् जन् प्लस इष ते आत्मनेपदम्. अभ्यासस्य अभ्यासः जन्. फलादिशेषत्वं जा. तद् जस्येव. जकारस्य जस्येव भवति. जकारः एव भवति. तो इत्वं जि जिजनिषते इति रूपं भवति. जनयितुमिच्छति इत्यर्थः. बुध अवगमने इति
अनदर उदाहरणम् एतद् दिवादि आत्मनेपदं बुध्यते इति अवगमनं नाम अंडरस्टैंडिंग तस्मात् लिट् लकारः प्रथमपुरुष एकवचनं तो अत्रापि द्वित्वं भवति बुद्ध बुद्ध प्लस तचयोर एसि रेचिति एष बुद्ध बुद्ध प्लस ए इति स्थिते अभ्यासः बुद्ध फलादिशेषत्वं बु बुबुधे इति रूपं भवति अत्र बकारस्य यशः बकारः एव आदेशः भवति अनदर एग्जांपल दा धातु तस्मात् लट् प्रत्यय लिट् प्रत्ययः प्रथम पुरुष एकवचनं दा इत्यस्य द्वित्वं दा दा नल् अभ्यासस्य ह्रस्वत्वं ददा नल् एतद् आकारान्त धातुः आत औ नलः इति 7134 सूत्रेण नल् इत्यस्य औ आदेशः तो अभ्यासः दा धातुः दा नल् इत्यस्य औ आदेशः दा प्लस औ वृद्धिः अभ्यासस्य अभ्यासः दकारः वर्तते तद् यस्यैव यशः यस्यैव भवति इति कृत्वा दकारः एव भवति अत्र दा इति अभ्यासः दा एव भवति दौ वृद्धिकृतः दौ इति ददौ इति रूपं भवति ददौ मीन्स he had given another example being विहायसा गतौ वादिगणः दयते अथवा दिवादिगणः दीयते तस्य लिटि प्रथम पुरुष एकवचनं so we will take up दीयते और दयते डी इति धातुः डी डी तथयोरेसि रेचिति एष अभ्यासः डी दकारः एव वर्तते ह्रस्वः भवति डी इति अत्र दकारः यस्यैव भवति इति कृत्वा आदेशोऽपि डकारः एव भवति डी डी प्लस ए यडादेशः डिड्ये इति रूपं भवति डिड्ये मीन्स he had flown over इत्यर्थः now we will go to the next sutra खरिच जलां चर इति पूर्वस्मात् सूत्रात् अनुवर्तते खरिच परतः जलां चरादेशो भवति उदाहरणम् उच्यते विद विदारणे इति धातोः उदाहरणं तस्मात् लुट् प्रथम पुरुष एकवचनं शतासी लुटोः इति तास् प्रत्ययः विद् तस्मात् तास् लुटः प्रथमस्य डारौ रसः इति डा इत्वा द टेर् लोपः so तास् प्लस डा will become ता so विद् इत्यस्य गुणः भेद लघुपद गुणः भेद प्लस ता अत्र एतद् परिशीलनीयः उदाहरणार्थं भेद अत्र दकारः झल् तस्मात् तकारः वर्तते खर् वर्तते तो अत्र झलां झर् भवति तो दकारस्य तकारादेशो भवति तो भेत्ता द्वितकारौ वर्तेते भेत्ता एवमेव विद् धातोः तुमुन् प्रत्यय लघुपद गुणः भेद प्लस तुम् अत्र दकारस्य झल्त्वं तकारस्य खर्त्वं तो दकारस्य चर् कृते दकारस्य तकारादेशो भवति यथा पूर्वं भेत्तुम् इति रूपं भवति एवमेव विद् प्लस तव्य इति स्थिते भेत्तव्यम् अत्रापि दकारस्य खर् आदेशः चर् आदेशः तकारः भेत्तव्यम् अनदर एग्जांपल युद्ध संघर्षे टू फाइट ए वार दिवादिगणः आत्मनेपदं
युध्यते इति रूपं भवति। तस्मात् सन् प्रत्यय युद्ध प्लस सन् द्वित्वं युद्ध युद्ध प्लस स अभ्यासः युद्ध इति फलादिशेषत्वं यु भवति। अत्र यु युद्ध प्लस स इति स्थिते अत्र युद्ध इति धातौ धकारः झल् तस्मात् सकारः वर्तते घर् वर्तते। तो घरिच इति सूत्रेण प्रथम धकारस्य चर्त्वं दकारः। तो तकारः चर्त्वं तकारः। तो धकारस्य तकारः युयुत्सते इति रूपं भवति। युयुत्सते युयुत्सते मीन्स योद्धुमिच्छति चर्। Then another example, आंग उपसर्ग पूर्वक रभ राभस्ये इति धातु द्वादिगणः आत्मनेपदम् आरभते इति रूपम्। तो तस्मात् सन् प्रत्ययः आरभ प्लस स द्वित्वम् आरभ रभ स। अत्र रभ धातोः एकं विशेष कार्यं वर्तते। सनि मी मा गु रव लव चक पद पदाम अचः इस् इति 7454 सूत्रेण अत्र लोपो अभ्यासस्य इति 7458 सूत्रेण अभ्यासस्य लोपः भवति। अनन्तरं धातौ अकारस्य रभ्भित्यस्य रेफात् परस्य अकारस्य इस्सिति आदेशो भवति। So when this adesha and abhyasasya lopa have been done, it becomes a iti upasarga ris plus b plus s. Atra ris b plus s. Atra ante sakara bhakara sakara sakaranam samyuktaksharam. अत्र संयुक्ताक्षरे सकारः आदौ भवति। कोः संयोगाद्योः अन्ते च इति 8229 सूत्रेण अत्र प्रथम सकारस्य लोपो भवति। So it becomes आंग रिब प्लस स रिब प्लस स। अत्र रिब प्लस सु इति स्थिते अत्र भकारः झल् भवति सकारः खर् भवति। तेन भकारस्य चर्त्वं भवति प्रकृतसूत्रेण। तो भकारस्य पकारः भवति। तो आरिप्स् इति रूपं भवति। तस्मात् शप् एण्ड् टिप् आरिप्सते इति रूपं भवति। आरिप्सते इत्युक्ते आरब्धुम् इच्छति इत्यर्थः। So we can take likewise labhadhato api, because in this 7454 sutre rabha labha achaha istiti sutram vartate. We can take labhadhatuha. We can take ang purvaka labha prapta dhatu atmanepadam labhate iti tasmat san a labh plus san. Atra dvitvam a labh labh s. अत्र अभ्यासस्य लोपः and then लकारादनन्तरवर्ती अकारस्य इस् आदेशः। So लिस् प्लस भ प्लस स अत्रापि सकार भकार सकाराणां संयुक्ताक्षरम्। अत्र कोः संयोगाद्योः इति प्रथम सकारस्य लोपः। So it becomes लिस् भ। So अत्र आलिस् प्लस भ प्लस स इति स्थिते अत्र when sakara is omitted alibh स भवति। अत्र प्रकृत सूत्रेण भकारः झल् सकारः खर् इति कृत्वा खरिचा इति सूत्रेण भकारस्य चर्त्वं पकारः। So it becomes libh will become lip, alips
आलिप्सते इति अत्र रूपं भवति आलब्धुमिच्छति इत्यर्थः. Now we will go to the next sutram. Va avasane jalam char iti anuvartate. Avasane avasanam nama viramo avasanam. पदस्य अंतः इत्यर्थः. तस्मादनन्तरं पदस्य पदातनन्तरं यत्किञ्चित् अक्षरं न भवति इत्यर्थः. वृत्तिः अवसाने वर्तमानानां जलां वा चरादेशो भवति. जलां जशो अन्ते इति सूत्रात् नित्यं जस्त्वे प्राप्ते अवसाने विकल्पेन चरः विधीयते. You can take up examples. Vacha paribhashane. Vacha paribhashane iti adadigane vartate. Vakti iti rupam. Asmat dhatoho unadi sutrena vachi इति चका इति रूपं भवति. वाच् इति प्रातिपदिकं भवति. अत्र चकारान्त स्त्रीलिङ्ग धातुः वाच् इति तस्य प्रथमा एकवचनम् उदाहरणत्वेन स्वीकुर्मः. वाच् प्लस् स् एतद् हलन्त शब्दः हल्ज्ञादि सूत्रेण सुलोपो भवति. सुलूपे कृते वाच् इति भवति. अत्र वाच् इति सुलोपे कृते तस्य पदत्वं भवति. वाच् इति पदान्ते चकारः वर्तते इति कृत्वा जलां जशो अन्ते इति सूत्रेण अत्र चकारस्य जकारो भवति. जस् वाज् भवति. एतत् पदं पुनः चोः कुः पदान्ते इति 8 to 30 सूत्रेण जकारस्य कुत्वे कृते गकारो भवति. वाग्. प्रकृत सूत्रेण गकारः झल् इति कृत्वा तस्य चर्त्वं विकल्पेन भवति. So it becomes गकारः विकल्पेन. So वाग् इति गकारान्तः जस्वन्तः और चर्त्वन्तः वाक् इति रूपद्वयमपि अत्र इष्यते. वाक् वाग्. Another dhatu, another word, tvacha samvarane iti dhatu, udadigana, tvachati, samvaranam nama, covering up. Tasmat piprachaya, tvachi plus pip, pip saralopi. So, tvachi iti padam bhavati, tasya प्रातिपदिकस्य प्रथमा विभक्तौ एकवचने त्वच् प्लस सु इति स्थिते हल्ज्ञाभ्यो दीर्घात् तुतिसि अपृक्तं हल् इति सु लोपो भवति. सो इट बिकम्स त्वच्. सो एतत् तस्य पदत्वं भवति इति कृत्वा पदान्ते जस्. सो चकारः भवति जकारः त्वज्. वा अवसाने इति प्रकृत सूत्रेण चकारः पुनः विकल्पेन. सो त्वच् आर् त्वज् प्रथमैकवचने रूपम्. अत्र पुनः चोः कुः इति त्वग् भवति. इट विल नॉट एंड देयर. त्वज् इति स्थिते चोः कुः इति त्वग् भवति. तस्मात् वा अवसाने इति ककारो भवति. त्वग् आर् त्वक्. Twag or twak, they mean the skin, because the skin covers the entire body. That is pratipadikam emanating from tvache samvarane iti dhatu. Another example, Swanam ligati. He tastes the dog's meat which are there.
श्वलिह श्वलिह तस्मात् विप्रत्ययः। तो क्विप् सर्वलोपि स्वलिह इति प्रातिपदिकं भवति। तस्य प्रथमा विभक्ति एकवचने स्वलिह प्लस स्व अज्ञाभ्यो दीर्घात् सुतिस्य अपृक्तं हाल् इति सु इत्यस्य लोपः स्वलिह इति रूपं भवति। अस्य पदत्वं भवति। तेन ओढः इति 8-31 सूत्रेण स्वलिढ इति भवति। अत्र झलां जशो अन्ते इति 8-39 सूत्रेण अत्र ढकारस्य जस्वं ढकारः। तो स्वलिढ इति रूपं भवति। प्रकृतसूत्रेण वा अवसाने इति चर्त्वं भवति। तो स्वलिट् ढकारस्य चर्त्वं टकारः स्वलिट् अथवा स्वलिड्। तो रूपद्वयं स्वलिट् आर् स्वलिड्। एवमेव त्रिष्टुप् इति पकारान्त शब्दः। तस्य प्रथमैकवचनं स अल्ज्ञाभ्यो दीर्घात् सुतिस्य प्लुप्तं हल् इति सु इत्यस्य लोपः त्रिष्टुप् पदान्ते जस्त्वं त्रिष्टुब् इति भवति। वा अवसाने इति प्रकृतसूत्रात् चर्त्वं विकल्पेन। तो त्रिष्टुप् आर् त्रिष्टुब् इति रूपद्वयं भवति। Now we will go to the next sutra. Ano apragrupyasya anunasikaha va avasane iti entire sutram purva sutram entire sutram atra pravartate. Ano apragrupyasya anunasikaha atra anna iti pratyahara पूर्वेण नकारेण प्रत्याहारः। अत्र आ इ उन इति नकारेण अण् प्रत्याहारः। So it consists of 3 letters a i u. So the vritti is like this. Anah apragrupyasya anunasikah. That means अप्रगृह्य संज्ञकस्य अणः अवसाने वर्तमानस्य वा अनुनासिक आदेशः भवति। अत्र अवसाने वर्तमानस्य आ इ उ इति तेषाम् अनुनासिकादेशः विकल्पेन भवति। अनुनासिकम् अननुनासिकं च भवतः इत्यर्थः। उदाहरणं दधि इति इकारान्त नपुंसकलिंग शब्दं स्वीकुर्मः। दधि तस्मात् प्रथमा एकवचने दधि प्लस स वमोर् नपुंसकात् इति 7:123 सूत्रेण अत्र सु इत्यस्य लोपः। So it becomes दधि. So this becomes पदम्। अत्र अन्ते इकारः वर्तते अण् प्रत्याहारे वर्तते। तद् इकारः अनुनासिकः नास्ति। तो तस्य अनुनासिकत्वम् आदेशः भवति विकल्पेन। तो दधि इति इकारस्य अनुनासिकत्वम् अथवा अननुनासिके विकल्पात् अनुनासिके दधि। तो दधि दधि इति रूपद्वयम्। एकम् अनुनासिक इकारः द्वितीयम् अननुनासिक इकारः। एवमेव उकारान्त नपुंसकलिंग शब्दः मधु शब्दः। मधु मीन्स हनी, दधि मीन्स कर्ड्स। मधु प्लस सु इति स्थिते त्वमोर् नपुंसकात् इति सुलोपो भवति। तो मधु तस्य अवसाने उकारः वर्तते अण् प्रत्याहारे वर्तते इति कृत्वा तस्य अनुनासिकादेशः विकल्पेन अनुनासिकत्वं कृतं चेत् मधु इति अनुनासिक सहित उकारः भवति। विकल्पेन अनुनासिक आदेशः न कृतं चेत् मधु इति अननुनासिक उकारः भवति। एवमेव कुमारी शब्दः मीषन्त शब्दः कुमारस्य स्त्री इति कुमारी। So this is मीषन्त शब्दः।
So here कुमारी प्लस प्रथमैकवचने सु इति स्थिते अत्रापि किं भवति अल्ज्ञाभ्यो दीर्घात् सुतिसि अपृक्तम् हल् इति सूत्रेण सु लोपो भवति। तो कुमारी इति प्रथमा एकवचन पदं भवति। अस्य अवसाने ईकारः वर्तते इति कृत्वा अत्र प्रथमपुरुषे प्रथमा विभक्ति एकवचने कुमारी शब्दः कुमारी इत्यस्य ईकारः अण् मध्ये वर्तते इति कृत्वा तस्य अनुनासिकत्वं विकल्पेन अनुनासिकत्वं कृतं चेत् कुमारी इति ईकारः अनुनासिकसहितम् अथवा अनुनासिकत्वम् अकृतं चेत् अनुनासिक कुमारी इति अनुनासिकरहित ईकारः वर्तते। देन् अनः इति किमर्थम् उक्तम्? अ इ उ यदि अवसाने यदि भवति अवसाने ऋकारः भवति चेत् ऋकारः अण्ण भवति। तो कर्तृ इति ऋकारान्त नपुंसकलिङ्गशब्दः कर्तृ इत्यस्य प्रथमा एकवचने सु इति स्थिते अत्रापि कर्तृ इत्येव रूपं भवति। कर्तृ कर्तॄणि कर्तॄणि इति रूपत्रयं भवति प्रथमा विभक्तौ। तन् कर्तृ इति ऋकारः अन्ते पदस्य अन्ते वर्तते इति ऋकारः अण्मध्ये नास्ति इति कृत्वा तस्य अनुनासिकत्वं न भवति। कर्तृ एवमेव हर्तृ हृ धातोः कृच् प्रत्ययः हर्तृ अप्रगृह्यस्य इति किमर्थम् उक्तं? लेट अस रिमेम्बर व्हाट इज प्रगृह्यम्। अत्र अण् अप्रगृह्यः भवेत् इति उक्तं। व्हाट इज प्रगृह्यम्? ईदूदेद् द्विवचनं प्रगृह्यम् इति 1:11 अन्त द्विवचनं प्रगृह्य संज्ञकं भवति इत्युक्तम्। सो हियर अग्नि शब्दं स्वीकुर्मः। अग्नि इति इकारान्त पुल्लिंग शब्दः प्रथमा द्विवचनम् अग्नि प्लस औ इति स्थिते अत्र प्रथमयोः पूर्वसवर्णः इति दीर्घः प्रथमयोः पूर्वसवर्ण दीर्घः इति सूत्रेण अत्र अग्नि प्लस औ इति स्थिते इकार औकारयोः पूर्वसवर्ण दीर्घः तो अग्नि इति रूपं भवति। तो अत्र अग्नि इति द्विवचनम् ईकारान्तं। so this becomes प्रगृह्य। so here तस्य ईकारस्य अनुनासिकत्वं न भवति। अग्नि एवमेव वायु शब्दात् द्विवचनं वायु प्लस औ इति स्थिते प्रथमयोः पूर्वसवर्णः दीर्घः इति वायु इति रूपं भवति। एतद् ऊकारान्त द्विवचनं ईदूरे द्विवचनम् इति सूत्रात् अस्य प्रगृह्यत्वं भवति। प्रगृह्यत्वात् तस्य अनुनासिकत्वं न भवति वायु इत्यस्य। Now we will take up the next sutra 58. अनुस्वारस्य ययि परसवर्णः. So here we are entering a new chapter. अनुस्वारस्य आदेशः. अनुस्वारस्य ययि परसवर्णः. अनुस्वारं we know. ययि इति यय इति प्रत्याहारः यकारादारभ्य कपय इति यकारपर्यन्तं. So यय contains from yakara up to kapay. So excluding hakara and shashasa ha, excluding shashasa ha, all the consonants are ingrained in yaya pratyahara. So anuswarasya yayi pare, yayi iti saptami ekavachanam. Yaya yaya आदि प्रत्यये परे परसवर्णः भवति इति अर्थः.
अत्र अनुस्वार अनुस्वारस्य अनुस्वारान्त शब्दः स्वीकरणीयः। अत्र इकारात् यत्र धातुः इकार इत्तु भवति इदित्तु भवति तस्य नुम् आदेशो भवति। तेन अत्र नुम् इत्यस्य नकारस्य अनुस्वारो भवति। तद् उदाहरणत्वेन स्वीकुर्मः। सो वन एग्जांपल इज शकी इति धातुः। शकी शङ्कायाम् इति धातुः। शङ्कते इति रूपम्। एतद् इदित् धातुः। अत्र इ इति अन्ते इत्। तो इदितो नुम् धातोः इति सूत्रेण 7158 सूत्रेण अत्र नुम् भवति। नुम् कुत्र भवति? विद् अचो अन्त्यात् परः इति सूत्रेण शकारस्य अनन्तरवर्ती अकारस्य तस्मात् परं नु भवति। सो शन्नक् इति रूपं भवति। शन्नक् तस्य नश्च अपदान्तस्य झलि शन्नक् इति धातोः परिवर्तितरूपं। तत् पदं न भवति। सो अपदान्तं भवति। नश्च अपदान्तस्य झलि इति सूत्रे सूत्रात् 8324 सूत्रात् अत्र नकारस्य अनुस्वारो भवति। सो शङ्क इति अनुस्वारसहितं भवति। शङ्क प्लस तृचि प्रत्ययः इडागम सहितः शङ्क प्लस इट् प्लस तृचि अत्र शङ्कितृ इति रूपं भवति। अत्र शङ्कितृ अनुस्वारात् परे ककारः वर्तते which is contained in यय। सो अत्र अनुस्वारस्य परसवर्ण आदेशः कृतश्चेत् अत्र परसवर्ण मीन्स् ककारस्य सवर्णं। सो ककारस्य सवर्णम् अनुस्वारस्य अनुस्वारः अपि नासिकास्थानिकः ककारस्य ककारस्य सवर्णः ख ग घ ङ इति अनुनासिकं स्वीकरणीयं भवति। सो शङ्कितृ इति अनुस्वारस्य स्थाने ख ग घ ङ भवति। शङ्कितृ प्रथमा विभक्ति एकवचने शङ्किता इति अनुस्वारस्य नकारः। एवमेव तुम् प्रत्ययान्ते शक् प्लस तुम् इति स्थिते शन्नक् प्लस तुम् शङ्क् प्लस तुम् शङ्कितुम् अत्रापि अनुस्वारस्य नकार अनुस्वारस्य कवर्गस्य अन्त्यवर्णस्य आदेशः शङ्कितुम्। तव्यत् प्रत्ययान्ते अपि शङ्कितव्यम्। नुम् इत्यस्य अनुस्वारः अनुस्वारस्य परसवर्णादेशः शङ्कितव्यम् इति रूपं भवति। Another dhatu will take idit dhatu only. Uchi unche. Unch means sanchayanam of grains around the fields. Uchi unche iti dhatu. Atra uchi dhatu idit iti krutva unnach iti rupam bhavati. उन नश्च अपदान्तस्य जलि इति नकारस्य अनुस्वारः अनुस्वारस्य ययि परसवर्णः इति कृत्वे चकारः ययुमध्ये वर्तते इति कृत्वे अत्र उञ्चितृ तृप्रत्यय इडागमसहित तृप्रत्यये उञ्चितृ इति भवति। प्रथमा विभक्ति एकवचने उञ्चिता इति रूपं भवति। एवं तुमुन् प्रत्ययान्ते एवमेव नुम् धातुः नुम् आगमः नकारस्य अनुस्वारः अनुस्वारस्य परसवर्णादेशः पराक्षरं छकारः वर्तते इति कृत्वा जाच्छाजाज्ञा भवति उञ्चितुम्। एवमेव तव्यत् प्रत्ययः उञ्चितव्यम् इति। अनदर धातु वित् इदित् कुडि दाहे कुण्डते इति रूपम्। अत्रापि कुड कुन्ड भवति। नकारस्य अनुस्वारः कुण्ड अनुस्वारस्य ययि परसवर्णः नकारः काठ डाढ न कुण्ड कुण्ड कुण्डिता तुमिन् प्रत्ययान्ते कुण्डितुम्
कुंडितव्यम. Another example, नदी समृद्धौ इदितो नुम धातोः इति नुमागमः नन्नद इति भवति. नकारस्य नच्च अपदान्तस्य झलि इति अनुस्वारः. अनुस्वारस्य ययि परसवर्णः पुनः नकारः एव. नन्दिता तुमुन् प्रत्ययान्ते नन्दितुं. तव्यत् प्रत्ययान्ते नन्दितव्यम्. The last example, कपि चलने कंपते इति भादि रूपम. कपि चलने, चलनम means shaking. अत्र कपि इदितो नुम धातोः कम्मप कन्नप इति नकारस्य अनुस्वारः. कंप अनुस्वारस्य ययि परसवर्णः. परसवर्णः प फ ब भ म. कंप कंप प्लस इडागम सहित तृच्. कंपितृ तस्य प्रथमा विभक्ति एकवचने कंपिता. तुमुन् प्रत्ययान्ते कंपितुं. तव्यत् प्रत्ययान्ते कंपितुं कंपितव्यम्. सर्वत्र अत्र नकारस्य अनुस्वारः अनुस्वारस्य परसवर्णः. But here there is one peculiarity here. कृ धातुः. अत्र कृ धातोः परस्मैपदी कृ धातोः लट्लकारे बहुवचने झि इति प्रत्ययः. उ इति विकरणं कृ प्लस उ प्लस झि इति स्तुते इति स्थिते गुणः कृ कर् भवति. अतौ अतौ उत् सार्वधातुके इति 6410 सूत्रेण अकारस्य उकारो भवति. सो इट बिकम्स कुर्. कुर्व अन्ति इति रूपं भवति. कुर्वन्ति इति रूपम्. अत्र कुर्वन्ति इति स्थिते अत्र नकारः तस्य अनुस्वारो भवति वा इति प्रश्नः. प्रथमं तु कुर्वन्ति इति नकारस्य नत्वं प्राप्तम्. अट्टुकुप्वाङ्नुं व्यवायेपि इति नत्वं प्राप्तम्. नत्वं इट इज 842 सूत्रेण प्राप्तम्. अत्र जो अन्तः इति 713 सूत्रेण अन्तादेशः प्राप्तः. सो अन्तादेशे कर्तव्ये नत्वम् असिद्धं भवति. सो नत्वस्य असिद्धत्वात् पूर्वं नकारस्य अनुस्वारः क्रियते. तेन नश्च अपदान्तस्य जलि इति 8324 सूत्रेण अनुस्वारो भवति. तस्यापि परसवर्णेन पुनर्नकारः एव भवति. सो तस्यापि असिद्धत्वात् पुनर्नत्वं न भवति. सो 842 इति नत्व प्राप्ति प्राप्तौ कर्तव्ये 8458 इति प्रकृतसूत्रम् असिद्धम् इति. एवं अनुस्वारीभूतः नत्वम् अतिक्राम्य अत्र अनुस्वारः न भवति. सो अत्र नकारस्य नकारोपि न भवति. कुर्वन्ति इति रूपं भवति. ययि इति किमर्थम् उक्तम् अत्र? आक्रम आंग पूर्वक क्रम धातुः. आक्रम तस्मात् लिट् स्या यतासि लुल्लुटोः. तो आक्रम प्लस स्या इति स्थिते अत्र मो अनुस्वारः इति मकारस्य अनुस्वारः आक्रम्स्या इति. अत्र अनुस्वारात् परः सकारः वर्तते, ययि न वर्तते इति कृत्वा अत्र परसवर्णः न भवति. आक्रम्स्यते इति रूपं भवति. आंग पूर्वक क्रम धातोः सन् प्रत्यये अपि आचिक्रंसते इति अनुस्वारस्य अनन्तरं सकारः वर्तते. ययि न भवति तद् इति कृत्वा अत्रापि अनुस्वारः एव भवति. आचिक्रंसते. Now with this sutram, let us come to the end of the lesson with the Shanti mantra. Om Sahana Bhavatu Sahanau Bhunaktu Sahaviryam Karavavahai
तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम